भगवद्गीता। श्रीमद्भगवद्गीता। अथ चतुर्दशोऽध्यायः। अथ चतुर्दशोऽध्यायः। श्रीभगवानुवाच। श्रीभगवानुवाच। परं भूयः प्रवक्ष्यामि। परं भूयः प्रवक्ष्यामि। ज्ञानानां ज्ञानमुत्तमम्। ज्ञानानां ज्ञानमुत्तमम्। यज्ञात्वा मुनयः सर्वे। यज्ञात्वा मुनयः सर्वे। परां सिद्धिमितो गताः। परां सिद्धिमितो गताः। इदं ज्ञानमुपाश्रित्य। इदं ज्ञानमुपाश्रित्य। मम साधर्म्यमागताः। मम साधर्म्यमागताः। सर्गेऽपि नोपजायन्ते। सर्गेऽपि नोपजायन्ते। प्रलये न व्यथन्ति च। प्रलये न व्यथन्ति च। मम यो निर्महद्ब्रह्म। मम यो निर्महद्ब्रह्म। तस्मिन् गर्भं दधाम्यहम्। तस्मिन् गर्भं दधाम्यहम्। सम्भवः सर्वभूतानां। सम्भवः सर्वभूतानां। ततो भवति भारत। ततो भवति भारत। सर्वयोनिषु कौन्तेय। सर्वयोनिषु कौन्तेय। मूर्तयः सम्भवन्ति याः। मूर्तयः सम्भवन्ति याः। तासां ब्रह्म महद्योनिः। तासां ब्रह्म महद्योनिः। अहं बीजप्रदः पिता। अहं बीजप्रदः पिता। सत्त्वं रजस्तम इति। सत्त्वं रजस्तम इति। गुणाः प्रकृतिसम्भवाः। गुणाः प्रकृतिसम्भवाः। निबध्नन्ति महाबाहो। निबध्नन्ति महाबाहो। देहे देहिनमव्ययम्। देहे देहिनमव्ययम्। तत्र सत्त्वं निर्मलत्वात्। तत्र सत्त्वं निर्मलत्वात्। प्रकाशकमनामयम्। प्रकाशकमनामयम्। सुखसङ्गेन बध्नाति। सुखसङ्गेन बध्नाति। ज्ञानसङ्गेन चानघ। ज्ञानसङ्गेन चानघ। रजोरागात्मकं विद्धि। रजोरागात्मकं विद्धि। तृष्णासङ्गसमुद्भवम्। तृष्णासङ्गसमुद्भवम्। तन्निबध्नाति कौन्तेय। तन्निबध्नाति कौन्तेय। कर्मसङ्गेन देहिनम्। कर्मसङ्गेन देहिनम्। तमस्त्वज्ञानजं विद्धि। तमस्त्वज्ञानजं विद्धि। मोहनं सर्वदेहिनां। मोहनं सर्वदेहिनां। प्रमादालस्य निद्राभिः। प्रमादालस्य निद्राभिः। तन्निबध्नाति भारत। तन्निबध्नाति भारत। सत्त्वं सुखे सञ्जयति। सत्त्वं सुखे सञ्जयति। रजः कर्मणि भारत। रजः कर्मणि भारत। ज्ञानमावृत्य। तु तमः। ज्ञानमावृत्य तु तमः। प्रमादे सञ्जयत्युत। प्रमादे सञ्जयत्युत। रजस्तमश्चाभिभूय। रजस्तमश्चाभिभूय। सत्त्वं भवति भारत। सत्त्वं भवति भारत। रजः सत्त्वं तमश्चैव। रजः सत्त्वं तमश्चैव। तमः सत्त्वं रजस्तथा। तमः सत्त्वं रजस्तथा। सर्वद्वारेषु देहेऽस्मिन्। सर्वद्वारेषु देहेऽस्मिन्। प्रकाश उपजायते। प्रकाश उपजायते। ज्ञानं यदा तदा विद्यात्। ज्ञानं यदा तदा विद्यात्। विवृद्धं सत्त्वमित्युत। विवृद्धं सत्त्वमित्युत। लोभः प्रवृत्तिरारम्भः। लोभः प्रवृत्तिरारम्भः। कर्मणामशमः स्पृहा। कर्मणामशमः स्पृहा। रजस्येतानि जायन्ते। रजस्येतानि जायन्ते। विवृद्धे भरतर्षभ। विवृद्धे भरतर्षभ। अप्रकाशो प्रवृत्तिश्च। अप्रकाशो प्रवृत्तिश्च। प्रमादो मोह एव च। प्रमादो मोह एव च। तमस्येतानि जायन्ते। तमस्येतानि जायन्ते। विवृद्धे कुरु नन्दन। विवृद्धे कुरु नन्दन। यदा सत्त्वे प्रवृद्धे तु। यदा सत्त्वे प्रवृद्धे तु। प्रलयं याति देहभृत्। प्रलयं याति देहभृत्। तदोत्तमविदां लोकान्। तदोत्तमविदां लोकान्। अमलान् प्रतिपद्यते। अमलान् प्रतिपद्यते। रजसि प्रलयं गत्वा। रजसि प्रलयं गत्वा। कर्मसङ्गिषु जायते। कर्मसङ्गिषु जायते। तथा प्रलीनस्तमसि। तथा प्रलीनस्तमसि। मूढयोनिषु जायते। मूढयोनिषु जायते। कर्मणः सुकृतस्याहुः। कर्मणः सुकृतस्याहुः। सात्विकं निर्मलं फलम्। सात्विकं निर्मलं फलम्। रजसस्तु फलं दुःखम्। रजसस्तु फलं दुःखम्। अज्ञानं तमसः फलम्। अज्ञानं तमसः फलम्। सत्त्वात् सञ्जायते ज्ञानम्। सत्त्वात् सञ्जायते ज्ञानम्। रजसो लोभ एव च। रजसो लोभ एव च। प्रमादमोहौ तमसो। प्रमादमोहौ तमसो। भवतो ज्ञानमेव च। भवतो ज्ञानमेव च। ऊर्ध्वं गच्छन्ति सत्त्वस्था। ऊर्ध्वं गच्छन्ति सत्त्वस्था। मध्ये तिष्ठन्ति राजसाः। मध्ये तिष्ठन्ति राजसाः। जघन्यगुणवृत्तिस्था। जघन्यगुणवृत्तिस्था। अधो गच्छन्ति तामसाः। अधो गच्छन्ति तामसाः। नान्यं गुणेभ्यः कर्तारम्। नान्यं गुणेभ्यः कर्तारम्। यदा द्रष्टानुपश्यति। यदा द्रष्टानुपश्यति। गुणेभ्यश्च परं वेत्ति। गुणेभ्यश्च परं वेत्ति। मद्भावं सोऽधिगच्छति। मद्भावं सोऽधिगच्छति। गुणानेतानतीत्यत्रीन्। गुणानेतानतीत्यत्रीन्। देही देहसमुद्भवान्। देही देहसमुद्भवान्। जन्म मृत्युजरा दुःख। दुःखैः। जन्म मृत्युजरा दुःखैः। विमुक्तोऽमृतमश्नुते। विमुक्तोऽमृतमश्नुते। अर्जुन उवाच। अर्जुन उवाच। कैर्लिङ्गैस्त्रीन् गुणानेतान्। कैर्लिङ्गैस्त्रीन् गुणानेतान्। अतीतो भवति प्रभो। अतीतो भवति प्रभो। किमाचारः कथं चैतान्। किमाचारः कथं चैतान्। त्रीन् गुणानतिवर्तते। त्रीन् गुणानतिवर्तते। श्री भगवानुवाच। श्री भगवानुवाच। प्रकाशं च प्रवृत्तिं च। प्रकाशं च प्रवृत्तिं च। मोहमेव च पाण्डव। मोहमेव च पाण्डव। न द्वेष्टि सम्प्रवृत्तानि। न द्वेष्टि सम्प्रवृत्तानि। न निवृत्तानि काङ्क्षति। न निवृत्तानि काङ्क्षति। उदासीनवदासीनो। उदासीनवदासीनो। गुणैर्यो न विचाल्यते। गुणैर्यो न विचाल्यते। गुणा वर्तन्त इत्येव। गुणा वर्तन्त इत्येव। योऽवतिष्ठति नेङ्गते। योऽवतिष्ठति नेङ्गते। समदुःखसुखः स्वस्थः। समदुःखसुखः स्वस्थः। समलोष्टाश्मकाञ्चनः। समलोष्टाश्मकाञ्चनः। तुल्यप्रिया प्रियो धीरः। तुल्यप्रिया प्रियो धीरः। तुल्यनिन्दात्मसंस्तुतिः। तुल्यनिन्दात्मसंस्तुतिः। मानापमानयोस्तुल्यः। मानापमानयोस्तुल्यः। तुल्यो मित्रारिपक्षयोः। तुल्यो मित्रारिपक्षयोः। सर्वारम्भपरित्यागी। सर्वारम्भपरित्यागी। गुणातीतः स उच्यते। गुणातीतः स उच्यते। मां च यो व्यभिचारेण। मां च यो व्यभिचारेण। भक्तियोगेन सेवते। भक्तियोगेन सेवते। सगुणान् समतीत्यैतान्। सगुणान् समतीत्यैतान्। ब्रह्मभूयाय कल्पते। ब्रह्मभूयाय कल्पते। ब्रह्मणो हि प्रतिष्ठाहम्। ब्रह्मणो हि प्रतिष्ठाहम्। अमृतस्याव्ययस्य च। अमृतस्याव्ययस्य च। शाश्वतस्य च धर्मस्य। शाश्वतस्य च धर्मस्य। सुखस्यैकान्तिकस्य च। सुखस्यैकान्तिकस्य च। ॐ तत्सदिति। ॐ तत्सदिति। श्रीमद्भगवद्गीतासु। श्रीमद्भगवद्गीतासु। उपनिषत्सु। उपनिषत्सु। ब्रह्मविद्यायां। ब्रह्मविद्यायां। योगशास्त्रे। योगशास्त्रे। श्रीकृष्णार्जुन संवादे। श्रीकृष्णार्जुन संवादे। गुणत्रय विभागयोगो नाम। गुणत्रय विभागयोगो नाम। चतुर्दशोऽध्यायः।